कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते अष्टमस्कन्धे अथ द्वादशोऽध्यायः। श्रीबादरायणुवाच वृषध्वजो निशम्येदं योषिद्रूपेण दानवान् मोहयित्वा सुरगणान् हरिसोममुपाययत्। वृषमारुह्य गिरिशः सर्वभूतगणैर्वृतः सह देव्याय यो द्रष्टुं यत्रास्ते मधुसूदनः। सभाजितो भगवता सादरं सोमयाभवः। सुपविष्ट उवाचेदं प्रतिपूज्य स्मयन् हरिं। श्रीमहादेव उवाच देवदेव जगद्व्यापी जगदीश जगन्मय सर्वेषामपि भावानां त्वमात्मा हेतुरीश्वरः। आद्यन्तावश्ययन्मद्यं मिदमन्यदहं वहि यतो वयस्य नैतानि तत्सत्यं ब्रह्मचिद्भवान्। तवैव चरणाम्भोजं श्रेयस्कामा निराशिषः वृषज्यो भयतः सङ्गं मुनयः समुपासते। त्वं ब्रह्म पूर्णमृतं विगुणं विशोकम् आनन्द्रमात्रमविकारमनन्यदन्यत्। विश्वस्य हेतुरुदयस्थितिसंयमानामात्मेश्वरस्य तदपेक्षतयानपेक्षः। एकस्त्वमेव सदसद्वयमद्वयं च स्वर्णं कृताकृतमिवेहनवस्तुभेदः। अज्ञानतस्त्वयि जनैर्विहितो विकल्पो यस्माद्गुणैर्व्यतिकरो निरुपाधिकस्य। त्वां ब्रह्म केचिदवयन्त्युत धर्ममेके एके परं सदसतो पुरुषं परेशम्। अन्ये वयन्ति नवशक्तियुतं परं त्वां केचिन्महापुरुषमव्ययमात्मतन्त्रम्। नाहं परायुरिषयो न मरीचिमुख्या जानन्ति यद्विरचितं खलु सत्त्वसर्गाः। यन्मायया मुषितचेतस ईश दैत्यमृत्यादय किमुत शश्वदभद्रवृत्ताः। स त्वं समीहितमदस्थितिजन्मनाशं भूते हितं च जगतो भवबन्धमोक्षौ। वायुर्यथा विशति खं च चराचराख्यं सर्वं तदात्मकतयावगमो वरुंसे। अवतारा मया दृष्टा रममाणस्य ते गुणैः सोऽहं तद्द्रष्टुमिच्छामि यत्ते योषिद्वपुर्धृतम्। येन सम्मोहिता दैत्याः पायिताश्चामृतं सुराः तद्रक्षव आयाता परं कौतूहलं हिनः। श्रीशुक उवाच एवम् अभ्यर्थितो विष्णुर्भगवान् शूलपाणिना प्रहस्य भावगम्भीरं गिरिशं प्रत्यभाषत। श्रीभगवान् उवाच कौतूहलाय दैत्यानां योषिद्वेषो मया कृतः। पश्यतासुरकार्याणि गते पीयूषभाजने तत्तेऽहं दर्शयिष्यामि दिदृक्षोऽसुरसत्तम। कामिनां बहुमन्तव्यं सङ्कल्पप्रबोधयं। श्रीशुक उवाच इति ब्रुवाणो भगवांस्तत्रैवान्तरधीयत। सर्वतश्चारयश्चक्षुर्भव आस्ते सहो मया। ततो ददर्शोपवने वरस्त्रियं द्विचेत्रपुष्पारुणपल्लवद्रुमे विक्रीडितं कन्दुकलीलयालसद् दुकूलपर्यस्तनितम्बमेखलाम्। आवर्तनोद्वर्तनकम्पितस्तन प्रकृष्टहारोरुभरैः पदे पदे प्रभज्यमानामिव मध्यतश्चलत् पदप्रवालं नयतिं ततस्ततः। दिक्षो भ्रमत्कन्दुकचापलैर्वशं
प्रोद्विग्नतारायतलोललोचनां स्वकर्णविभ्राजितकुण्डलोलशत् कपोलनीलालकमण्डिताननां सलद्दुकूलं कवरीं च विच्युतां न संयन्यतीं वामकरेण वल्गुना विनग्नतीमन्यकरेण कन्दुकं विमोहयन्तीं जगदात्ममायया तां वीक्ष्य देव इति कन्दुकलीलयेश व्रीडास्फुटस्मितविशिष्टकटाक्षमुष्टः स्त्रीप्रेक्षणप्रतिसमीक्षणविह्वलात्मा नात्मानमन्तिक उमां स्वगणाश्च वेद तस्याकराग्रात् स तु कन्दुको यदा गतो विदूरं तमनुव्रजस्त्रियाः वाशससूत्रं लघुमारुतो हरत् भवस्य देवस्य किलानुपश्यतः एवं तां रुचिरापाङ्गीं दर्शनीयां मनोरमां दृष्ट्वा तस्यां मनश्चक्रे विसज्जन्त्यां भवः किल तया प्रहतविज्ञानस्तत्कृतस्मरविह्वलः भवान्या अपि पश्यन्त्या गतर्हिस्तत्पदं ययौ सा तमायान्तमालोक्य विवस्रा व्रीडिताभृशं निलीयमाना वृक्षेषु हसन्ती नान्वतिष्ठत तामन्वगच्छद्भगवान् भवप्रमुषितेन्द्रियः कामस्य च वशं नीतः करेणुमिव यूथपः सोऽनुवृज्यातिवेगेन गृहीत्वा निच्छतिं श्रियं केशवन्द उपानीय बाहुभ्यां परिशस्वजे सोपगूढा भगवता कर्णाकारिणी यथा यतस्ततः प्रसर्पन्ति विप्रकीर्णशिरोरुहा आत्मानं मोचयित्वाङ्ग सुरर्षभभुजान्तरात् प्राद्रवत्सा पृथुश्रोणी मायादेव विनिर्मिता तस्यासौ पदवीं रुद्रो विष्णोरद्भुतकर्मणः प्रतपद्यत कामेन वैरिणेव विनिर्जितः तस्यानुधावतो रेतस्कन्दामोगरेतसः शुष्मिणो यूथपश्येव वासितामनुधावतः यत्र यत्रापतन्मय्यां रेतस्तस्य महात्मनः तानि रूपस्य हेम्नश्च क्षेत्राण्यासन्महीपते सरत्सरसु शैलेषु वनेषु उपवनेषु च यत्र क्वचास्कन्दृशयस्तत्र सन्निहितो हरः स्कन्ने रेतशिशो पश्यत् आत्मानं देवमायया जडीकृतं नपश्रेष्ठ सन्न्यवर्तत कश्मलात् तथावगतमाहात्म्य आत्मनो जगदात्मनः अपरिज्ञेयवीर्यस्य न मेने तदुहाद्भुतं तमविक्लवमव्रीडम् आलक्ष्य मधुसूदनः उवाच परमप्रीतो बिभ्रत्स्वां पौरुषीं तनुं श्री भगवान उवाच दृष्टा त्वं विबुधश्रेष्ठ स्वाप्निष्टामात्मना स्थितः यन्मे स्त्रीरूपया स्वैरं मोहितोऽप्यङ्गमायया को नु मे तितरेन्मायां विषक्तस्त्वधृते पुमान् तास्तान् विसृजतिं भावान् दुस्तरामकृतात्मभिः श्रेयं गुणमयी माया न त्वामम् अभिभविष्यति मया समेता कालेन कालरूपेण भागशः श्रीशुक उवाच एवं भगवता राजन् श्रीवत्साङ्केन शतक्रतः आमन्त्य तं परिक्रम्य सगणस्वालयं ययौ आत्मांशभूतां तां मायां भवानीं भगवान् भवः संशतामृषमुख्यानां प्रीत्याचष्टाथ भारत अपि व्यपश्यत्वमजस्य मायां परस्य पुंस परदेवताया अहं कलानां वृषभो विमुह्ये यया वशोऽन्ये किमुता स्वतन्त्राः यं मां पृच्छस्त्वमुपेत्य योगात् समासहस्रान्त उपारतं वै स एष साक्षात् पुरुष पुराणो न यत्र कालो विशते न वेदः
श्रीशुक उवाच इति ते विहितस्तात विक्रमशार्ङ्गधन्वनः सिन्धोर्निर्मथने येन धृतपृष्ठे महाचलः एतन्मुहुः कीर्तयतोऽनुशृण्वतो नरेष्यते जातु समोद्यम क्वचित् यदोत्तमश्लोकगुणानुवर्णनम् समस्तसंसारपरिश्रमापहम् असदविषयमग्निं भावगम्यं प्रपन्नान् अमृतममरवर्या नाशयत्सिन्धुमथ्यम् कपटयुवतिवेषो मोहयन् यः सुरारीं तमहमुपश्रुतानां कामपूरं नतोऽस्मि। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे शङ्करमोहनं नाम द्वादशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।